चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदां श्रीनारायण उवाच नं वरदायै नमो नमः नमः कश्यपकन्याय शङ्करायै नमो नमः बं बालानां रक्षणकर्ते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते जगत्कार्ये नमो नमः तं तपस्विन्ये च योगिन्ये नागस्वप्ने नमो नमः साध्वे तपस्यारूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्राद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वै विश्वप्यामृतं भवति वंशजानां नागभयम् नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमहिते ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदाम् श्रीनारायण उवाचो नं नम नमसिद्धेश्वरूपायै वरदायै नमो नमः नमः कश्यपकन्याय शङ्कराय नमो नमः बं बालानां रक्षणकर्ते नागदेव्यै नमो नमः नम आस्तिकमात्रे जगत्कार्ये नमो नमः तं तपस्विन्ने च नागस्वप्ने नमो नमः साध्वे तपस्यारूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदम् श्राद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमहिते ॐ चं चारु सर्वाङ्गं सुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदां श्रीनारायण उवाचो नं नमःसिद्धेश्वरूपायै नमो नमः नमः कश्यपकन्याय शङ्करायै नमो नमः लानां रक्षणकरते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते नमो नमः तं तपस्विन्ने च नागस्वप्ने नमो नमः साध्वे तपस्यारूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्राद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमय ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदां श्रीनारायण उवाच नम नं नमसिद्धेश्वरूपाय वरदाय नमो नमः नमः कश्यपकन्याय शङ्कराय नमो नमः बं बालानां रक्षणकरते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते जगत्कार्यै नमो नमः तं तपस्विन्ने च नागस्वप्ने नमो नमः साध्वे रूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्रद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमहिते ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहराम् नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदा श्रीनारायण उवाचो नं नमःसिद्धेश्वरूपाय वरदायै नमो नमः नमः कश्यपकन्याय शङ्करायै नमो नमः बं बालानां रक्षणकरते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते जगत्कार्ये नमो नमः तं तपस्विन्ये च योगिन्ये नागस्वप्ने नमो नमः साध्वे तपस्यारूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्राद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमहिते ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदां श्रीनारायण उवाच नं नम नमसिद्धेश्वरूपाय वरदाय नमो नमः नमः कश्यपकन्याय शङ्कराय नमो नमः बं बालानां रक्षणकरते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते नमो नमः तं तपस्विन्ने च नागस्वप्ने नमो नमः साध्वे रूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्रद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमहिते ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहराम् नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदा श्रीनारायण उवाचो नं नमः नम सिद्धेश्वरूपायै वरदाय नमो नमः नमः कश्यपकन्याय शङ्करायै नमो नमः बं बालानां रक्षणकरते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते जगत्कार्ये नमो नमः तं तपस्विन्ये च योगिन्ये नागस्वप्ने नमो नमः साध्वे तपस्यारूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्राद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमयति ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदां श्रीनारायण उवाच नम नमसिद्धेश्वरूपाय वरदायै नमो नमः नमः कश्यपकन्याय शङ्कराय नमो नमः बं बालानां करते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते जगत्कार्यै नमो नमः तं तपस्विन्ने च योगिन्ये नागस्वप्ने नमो नमः साध्वे रूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्रद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमहिते ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहराम् नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदां श्रीनारायण उवाचो नं नमःसिद्धेश्वरूपायै वरदाय नमो नमः नमः कश्यपकन्याय नमो नमः बं बालानां रक्षणकरते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते जगत्कार्ये नमो नमः तं तपस्विन्ये च योगिन्ये नागस्वप्ने नमो नमः साध्वे तपस्यारूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्राद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमयति ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदां श्रीनारायण उवाच नम नं नमसिद्धेश्वरूपाय वरदाय नमो नमः नमः कश्यपकन्याय शङ्कराय नमो नमः बं बालानां रक्षणकरते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते जगत्कार्यै नमो नमः तं तपस्विन्ने च योगिन्ये नागस्वप्ने नमो नमः साध्वे रूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्रद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमहिते ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहराम् नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदां श्रीनारायण उवाच नं नमसिद्धेश्वरूपायै नम वरदाय नमो नमः नमः कश्यपकन्यायै नमो नमः बं बालानां करते नागदेव्यै नमो नमः नमः आस्तिकमात्रे ते नमो नमः तं तपस्विन्ये च नागस्वप्ने नमो नमः साध्वे तपस्यारूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीम् मनसायास्तवं महता यः पठति नित्यमिदं श्रद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वोऽप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नमहि ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदां श्रीनारायण उवाच नं वरदायै नमो नमः नमः कश्यपकन्याय शङ्करायै नमो नमः बं बालानां रक्षणकरते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते नमो नमः तं तपस्विन्ये च योगिन्ये नागस्वप्ने नमो नमः साध्वे तपस्यारूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदं श्रद्धमेद्वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वोऽप्यामृतं भवति वंशजानां नागभयम् नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नम इति ॐ चं चारुचम्पकवर्णाभां सर्वाङ्गं सुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदाम् श्रीनारायण उवाचो नं नम नमसिद्धेश्वरूपायै वरदायै नमो नमः नमः कश्यपकन्याय शङ्कराय नमो नमः बं बालानां करते नागदेव्यै नमो नमः नम आस्तिकमात्रे ते जगत्कार्ये नमो नमः तं तपस्विन्ने च नागस्वप्ने नमो नमः साध्वे रूपाय शुम्भशिष्ये च ते नमः इति ते कथितं लक्ष्मीं मनसायास्तवं महता यः पठति नित्यमिदम् वापि भक्तितः न तस्य सर्वभीतिर्वये विश्वोऽप्यामृतं भवति वंशजानां नागभयं नास्ति श्रवणमात्रतः नास्ति श्रवणमात्रतः ॐ नम इति